नमस्कार. ऑल इन वन चॅनलमध्ये मी अनघा आपल्या सर्वांचे स्वागत करते. तर मी आज वाचून दाखवणार आहे संस्कृत गोष्ट. या गोष्टीचं नाव आहे काकस्य उपायः. आपण पाहू शकता इथे चित्र पण दिसत आहे. तर ही गोष्ट वाचल्यानंतर आपल्याला कसे वाटेल, तर आपल्या ज्या प्रतिक्रिया आहेत त्या मला कमेंट्स बॉक्समध्ये द्या आणि चॅनलला लाईक करा, सबस्क्राईब करा आणि शेअर करा. तर आपण वाचायला सुरुवात करूयात. गोष्टीचे नाव आहे काकस्य उपायः. कश्चन महावृक्षः आसीत्. तत्र एकः काकः पत्न्या सह वसति स्म. तस्य एव वृक्षस्य कोटरे एकः कृष्णसर्पः अपि वसति स्म. यदा काकी प्रसूता भवति तदा कृष्णसर्पः तस्याः शावकान् खादति स्म. एतेन काकः काकी च महत् दुःखम् अनुभवतः स्म. अतः एकदा काकः स्वमित्रस्य शृगालस्य समीपं गत्वा उक्तवान्, भोः मित्रः, सः कृष्णसर्पः कथंचित् मारणीयः, उपायं सूचयतु इति. शृगालः एकम् उपायं सूचितवान्. तत् श्रुत्वा काकः बहु सन्तुष्टः. तदनन्तरं काकः उड्डयनं कुर्वन् नगरम् आगतवान्. तत्र महाराजस्य प्रासादस्य सरोवरे अन्तःपुरस्त्रियः जलक्रीडायां मग्नाः आसन्. तासां वस्त्राणि आभरणानि च सरोवरस्य सोपानेषु स्थापितानि आसन्. काकः तत्र गतवान्. एकः सुवर्णहारं स्वीकृत्य अरण्याभिमुखं प्रस्थितवान्. तत् दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः. काकः अरण्यम् आगत्य महावृक्षस्य कोटरे तं हारं पातितवान्. स्वयं दूरं गतवान् च. राजभटाः तत्र आगतवन्तः. कोटरे हारं दृष्टवन्तः. तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्. राजभटाः दण्डप्रहारेण तं मारितवन्तः. हारं च नीतवन्तः. तदनन्तरं काकः स्वपत्न्या सह सुखेन जीवितवान्. धन्यवाद.